ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। द्वितीयोऽध्यायः, from shloka number 26 till shloka number 50. चूडामणिं तथा दिव्यम्। चूडामणिं तथा दिव्यं, चूडामणिं तथा दिव्यं, चूडामणिं तथा दिव्यं। कुण्डले कटकानि च। कुण्डले खटकानि च, कुण्डले कटकानि च, कुण्डले कटकानि च। अर्धचन्द्रं तथा शुभ्रम्। अर्धचन्द्रं तथा शुभ्रम्, अर्धचन्द्रं तथा शुभ्रम्, अर्धचन्द्रं तथा शुभ्रम्। केयूरान् सर्वबाहुषु। केयूरान् सर्वबाहुषु, केयूरान् सर्वबाहुषु, केयूरान् सर्वबाहुषु। नूपुरौ विमलौ तद्वद्। नूपुरौ विमलौ तद्वद्, नूपुरौ विमलौ तद्वद्, नूपुरौ विमलौ तद्वद्। ग्रैवेयकमनुत्तमम्। ग्रैवेयकमनुत्तमम्, ग्रैवेयकमनुत्तमम्, ग्रैवेयकमनुत्तमम्। अङ्गुलीयकरत्नानि। अङ्गुलीयकरत्नानि, अङ्गुलीयकरत्नानि, अङ्गुलीयकरत्नानि। समस्तास्वङ्गुलीषु च। समस्तास्वङ्गुलीषु च, समस्तास्वङ्गुलीषु च, समस्तास्वङ्गुलीषु च। विश्वकर्मा ददौ तस्यै। विश्वकर्मा ददौ तस्यै, विश्वकर्मा ददौ तस्यै, विश्वकर्मा ददौ तस्यै। परशुं चातिनिर्मलम्। परशुं चाति निर्मलं, परशुं चाति निर्मलं, परशुं चाति निर्मलम्। अस्त्राण्यनेकरूपाणि। अस्त्राण्यनेकरूपाणि, अस्त्राण्यनेकरूपाणि, अस्त्राण्यनेकरूपाणि। तथा वेद्यं च दंशनम्। तथा भेद्यं च दंशनं, तथा भेद्यं च दंशनं, तथा भेद्यं च दंशनम्। अम्लानपङ्कजां मालाम्। अम्लानपङ्कजां मालाम्, अम्लानपङ्कजां मालाम्, अम्लानपङ्कजां मालाम्। शिरस्युरसि चापराम्। शिरस्युरसि चापराम्, शिरस्युरसि चापराम्, शिरस्युरसि चापराम्। अदधज्जलधिस्तस्यै। अददज्जलधिस्तस्यै, अददज्जलधिस्तस्यै, अददज्जलधिस्तस्यै। पङ्कजं चातिशोभनम्। पङ्कजं चातिशोभनं, पङ्कजं चातिशोभनं, पङ्कजं चातिशोभनम्। हिमवान् वाहनं सिंहम्। हिमवान् वाहनं सिंहं, हिमवान् वाहनं सिंहं, हिमवान् वाहनं सिंहम्। रत्नानि विविधानि च। रत्नानि विविधानि च, रत्नानि विविधानि च, रत्नानि विविधानि च। दधावशून्यं सुरया। ददावशून्यं सुरया, ददावशून्यं सुरया, ददावशून्यं सुरया। पानपात्रं धनाधिपः। पानपात्रं धनाधिपः, पानपात्रं धनाधिपः,। पानपात्रं धनाधिपः। शेषश्च सर्वनागेशो। शेषश्च सर्वनागेशो। शेषश्च सर्वनागेशो। शेषश्च सर्वनागेशो। महामणिविभूषितम्। महामणिविभूषितं। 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 नागहारं दधौ तस्यै। नागहारं ददौ तस्यै। नागहारं ददौ तस्यै। नागहारं ददौ तस्यै। दत्ते यः पृथिवीमिमाम्। दत्ते यः पृथिवीमिमां। धत्ते यः पृथिवीमिमां। धत्ते यः पृथिवीमिमाम्। अन्यैरपि सुरैर्देवी। अन्यैरपि सुरैर्देवी। अन्यैरपि सुरैर्देवी। अन्यैरपि सुरैर्देवी। भूषणैरायुधैस्तथा। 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 सम्मानिताननादोच्छैः। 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 साट्टहासं मुहुर्मुहुः। साट्टहासं मुहुर्मुहुः। साट्टहासं मुहुर्मुहुः। साट्टहासं मुहुर्मुहुः। तस्यानादेन घोरेण। तस्यानादेन घोरेण। तस्यानादेन घोरेण। तस्यानादेन घोरेण। कृत्स्नमापूरितन्नभः। कृत्स्नमापूरितं नभः। कृत्स्नमापूरितं नभः। कृत्स्नमापूरितं नभः। अमायतातिमहता। अमायताति महता। अमायताति महता। अमायताति महता। प्रतिशब्दो महानभूत्। प्रतिशब्दो महानभूत्। प्रतिशब्दो महानभूत्। प्रतिशब्दो महानभूत्। चुक्षुभुः सकला लोकास्। चुक्षुभुः सकला लोकाः। चुक्षुभुः सकला लोकाः। चुक्षुभुः सकला लोकाः। समुद्राश्च चकम्पिरे। समुद्राश्च चकम्पिरे। समुद्राश्च चकम्पिरे। समुद्राश्च चकम्पिरे। चचाल वसुधा चेलुस्। चचाल वसुधा चेलुस्। चचाल वसुधा चेलुस्। चचाल वसुधा चेलुस्। सकलाश्च महीधराः। सकलाश्च महीधराः। सकलाश्च महीधराः। सकलाश्च महीधराः। जयेति देवाश्च मुदा। जयेति देवाश्च मुदा। जयेति देवाश्च मुदा। जयेति देवाश्च मुदा। तामूचुः सिंहवाहिनीम्। तामूचुः सिंहवाहिनीं। तामूचुः सिंहवाहिनीं। तामूचुः सिंहवाहिनीं। तुष्टुवुर्मुनयश्चैनाम्। तुष्टुवुर्मुनयश्चैनां। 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 भक्तिनम्रात्ममूर्तयः। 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 अतिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं दृष्ट्वा समस्तं संक्षुब्धं दृष्ट्वा समस्तं संक्षुब्धं दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः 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 सन्नद्धा किल सैन्यास्ते सन्नद्धा किल सैन्यास्ते सन्नद्धा किल सैन्यास्ते सन्नद्धा किल सैन्यास्ते समुत्तस्तुर् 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 उदायुधाः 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 आः किमेतदिति क्रोधात् आः किमेतदिति क्रोधात् आ किमेतदिति क्रोधात् आः किमेतदिति क्रोधात् आभाष्य महिषासुरः आभाष्य महिषासुरः आभाष्य महिषासुरः आभाष्य महिषासुरः अभ्यधावत तं शब्दम् अभ्यधावत तं शब्दम् अभ्यधावत तं शब्दम् अभ्यधावत तं शब्दम् अशेषैरसुरैर्वृतः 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 सदधर्ष ततो देवीम् सददर्श ततो देवीं सददर्श ततो देवीं सददर्श ततो देवीं Here, sa and the should be combined just like how we did. Sadha. You should not say sa dadarsha. It should be said as sadadarsha tato devim vyaptalokatrayam tvisha. सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्यानतभुवम् पादाक्रान्त्यानतभुवं पादाक्रान्त्यानतभुवं पादाक्रान्त्यानतभुवम् किरीटोल्लिखिताम्भराम् किरीटोल्लिखितां परां किरीटोल्लिखितां बरां किरीटोल्लिखितां बरां शोभिताशेषपातालाम् क्षोभिता शेषपाताळां क्षोभिता शेषपाताळां क्षोभिता शेषपाताळां धनुर्ज्यानि स्वनेन ताम् धनुर्ज्यानिस्वनेन तां धनुर्ज्यानिस्वनेन तां धनुर्ज्यानिस्वनेन तां दिशो भुजसहस्रेण दिशो भुजसहस्रेण दिशो भुजसहस्रेण दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् समन्ताद्व्याप्य संस्थितां समन्ताद्व्याप्य संस्थितां समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धम् ततः प्रववृते युद्धं ततः प्रववृते युद्धं ततः प्रववृते युद्धं तया देव्या सुरद्विषाम् तया देव्यासुरद्विषां तया देव्यासुरद्विषां तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैर्। शस्त्रास्त्रैर्बहुधा मुक्तैर् शस्त्रास्त्रैर्बहुधा मुक्तैर् शस्त्रास्त्रैर्बहुधा मुक्तैर् आदीपितदिगन्तरम्। आदीपितदिगन्तरम् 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 महिषासुरसेनानीश। महिषासुरसेनानीश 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 शिक्षुराख्यो महासुरः। चिक्षुराख्यो महासुरः चिक्षुराख्यो महासुरः चिक्षुराख्यो महासुरः युयुधे चामरैश्चान्यैः। युयुधे चामरश्चान्यैः युयुधे चामरश्चान्यैः युयुधे चामरश्चान्यैः चतुरङ्गबलान्वितः। चतुरङ्गबलान्वितः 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 रथानामयुतैः षड्भिर्। रथानामयुतैः षड्भिर् रथानामयुतैः षड्भिर् रथानामयुतैः षड्भिर् उदग्राख्यो महासुरः। उदग्राख्यो महासुरः उदग्राख्यो महासुरः उदग्राख्यो महासुरः अयुध्यतायुतानां च। अयुध्यतायुतानां च अयुध्यतायुतानां च अयुध्यतायुतानां च सहस्रेण महाहनुः। सहस्रेण महाहनुः सहस्रेण महाहनुः सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैर्। पञ्चाशद्भिश्च नियुतैर् पञ्चाशद्भिश्च नियुतैर् पञ्चाशद्भिश्च नियुतैर् असिलो मा महासुरः। असिलो मा महासुरः असिलो मा महासुरः असिलो मा महासुरः अयुतानां शतैः षड्भिर्। अयुतानां शतैः षड्भिर् अयुतानां शतैः षड्भिर् अयुतानां शतैः षड्भिर् बाष्कलो युयुधे रणे। भाष्कलो युयुधे रणे भाष्कलो युयुधे रणे भाष्कलो युयुधे रणे गजवाजिसहस्रौघैर्। गजवाजिसहस्रौघैर् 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 अनेकैः परिवारितः। अनेकैः परिवारितः अनेकैः परिवारितः अनेकैः परिवारितः वृतो रथानां कोट्या च। वृतो रथानां कोट्या च वृतो रथानां कोट्या च वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। युद्धे तस्मिन्न युध्यत युद्धे तस्मिन्न युध्यत युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च। भिडालाख्यो युतानां च भिडालाख्यो युतानां च बिडालाख्यो युतानां च पञ्चाशद्भिरतायुतैः। पञ्चाशद्भिरतायुतैः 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 पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र। युयुधे संयुगे तत्र युयुधे संयुगे तत्र। युयुधे संयुगे तत्र रथानां परिवारितः। रथानां परिवारितः। रथानां परिवारितः। रथानां परिवारितः। अन्ये च तत्रायुतशो। अन्ये च तत्रायुतशो। अन्ये च तत्रायुतशो। अन्ये च तत्रायुतशो। रतनागहयैर्वृताः। रथनागहयैर्वृताः। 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 युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। सह तत्र महासुराः। सह तत्र महासुराः। सह तत्र महासुराः। सह तत्र महासुराः। कोटिकोटिसहस्रैस्तु। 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 रथानां दन्तिनां तथा। रथानां दन्तिनां तथा। रथानां दन्तिनां तथा। रथानां दन्तिनां तथा। हयानां च वृथो युद्धे। हयानां च वृतो युद्धे। हयानां च वृतो युद्धे। हयानां च वृतो युद्धे। तत्राभून्महिषासुरः। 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 तोमरैर्बिन्दिपालैश्च। तोमरैर्बिन्धिपालैश्च। तोमरैर्बिन्धिपालैश्च। तोमरैर्बिन्दिपालैश्च। शक्तिभिर्मुसलैस्तथा। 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 युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। युयुधुः संयुगे देव्या। खड्गैः परशुपट्टिशैः। खड्गैः परशुपट्टिशैः। खड्गैः परशुपट्टिशैः। खड्गैः परशुपट्टिशैः। केचिच्चक्षुपुः केचिच्च चिक्षुपुः शक्तिः। केचिच्च शिक्षुपुः शक्तिः। केचिच्च चिक्षुपुः शक्तिः। केचित् पाशांस्तथा परे। केचित् पाशांस्तथा परे। केचित् पाशांस्तथा परे। केचित् पाशांस्तथा परे। Here, even in this vakyam, Shaktihi and K. So Shakti K, the K sound along with the Visarga, it changes. So Ke chit cha chik shupu Shakti Ke chit pashams tata pare, it goes like that. The K sound is imbibed within the Visarga. Shakti Ke chit pashams tata pare. केचित् च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे। केचित् च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे। केचित् च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे। देवीं खड्गप्रहारैस्तु। देवीं खड्गप्रहारैस्तु। देवीं खड्गप्रहारैस्तु। देवीं खड्गप्रहारैस्तु। एतां हन्तुं प्रचक्रमुः। तेतां हन्तुं प्रचक्रमुः। तेतां हन्तुं प्रचक्रमुः। तेतां हन्तुं प्रचक्रमुः। सापि देवी ततस्तानि। सापि देवी ततस्तानि। सापि देवी ततस्तानि, सापि देवी ततस्तानि। शस्त्राण्यस्त्राणि चण्डिका। शस्त्राण्यस्त्राणि चण्डिका, शस्त्राण्यस्त्राणि चण्डिका, शस्त्राण्यस्त्राणि चण्डिका। लीलयैव प्रचिच्छेद। लीलयैव प्रचिच्छेद, लीलयैव प्रचिच्छेद, लीलयैव प्रचिच्छेद। निजशस्त्रास्त्रवर्षिणी। निजशस्त्रास्त्रवर्षिणी, निजशस्त्रास्त्रवर्षिणी, निजशस्त्रास्त्रवर्षिणी। ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्री जगदम्बार्पणमस्तु। गुरुभ्यो नमः।